श्रीकृष्णशरणाष्टकं। स्वामिनी चिन्तया चित्तखेदखिन्नमुखाम्बुजः निमीलनेत्रयुगलः श्रीकृष्णः शरणं मम। मनोजभावभरितो भावयन्मनसारथिं मीलनक्याकुलमनाः श्रीकृष्णः शरणं मम। निःश्वासशुष्यद्वदनो मधुराधरपल्लवः मुरलीनादनिरतः श्रीकृष्णः शरणं मम। निकुञ्जमन्दिरान्तस्थ समुपल्लवतल्पकृत् प्रतीक्षमान स्वप्राप्तिं श्रीकृष्णः शरणं मम। वियोगभावविहसद्वदनाम्बुजसुन्दरः आकर्ण यन्नलिरुतं श्रीकृष्णः शरणं मम। मुच्छन्नशूनि विलुठन् गायन्मत्त इव क्वचित् नृत्यन् रसासक्तमनाः श्रीकृष्णः शरणं मम। शयान एकतस्तल्पे प्रसबद्धन्तसिद्धये प्रबोधपश्चात्तप्तोयः श्रीकृष्णः शरणं मम। रसात्मरसरीतिज्ञो रसलीलापरायणः रसात्मगोपीरसिकः श्रीकृष्णः शरणं मम। इति श्रीकृष्णशरणाष्टकं सम्पूर्णम्।